गदेषु चापपरिखान् शूलं भूसुण्डिं शिरः शङ्खं सन्ददधिं पुरैस्त्रिनयनं सर्वाङ्गभूषावृतां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैडभं नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् सद्यश्चिन्नशिर कृपाणमभयं हस्तैर्वरं बिभ्रतिं घोरास्यां शिरसां स्रजासुरुचिरामुन्मुक्तकेशावलिं सृक्यासृक्प्रवहां श्मशाननिलयां श्रुत्योशवालं कृतिं श्यामाङ्गीं कृतमेखलां शवकरैर्देवीं भजे कालिकाम् रक्ताङ्गीं रक्तवस्त्रां करिवरविलसत्कुण्डलां चण्डदंष्ट्रां कण्डोद्यन्मुण्डमालां परिसरविलसद्भूतपैशाचवृन्दां घोरां घोराट्टहासां करकलितकपालासिरौद्रां त्रिनेत्रां शत्रूणां प्राणहन्त्रीं शिशुशशिमकुडां भावयेद्भद्रकाळीं काळीं मेघसमप्रभां त्रिनयनां वेतालकण्ठस्थितां खड्गं खेडकपालधारिकशिरः कृत्वा कराग्रेषु च भूतप्रेतपिशाचमात्रसहितां मुण्डस्रजालं कृतां वन्दे